जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्न हनुमत्समेत श्रीरामचन्द्र परब्रह्मणे नमः। सर्गः 19 श्लोक नंबर 1। अथ एकोनविंशः सर्गः। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितम्। ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपम् प्रावेपतवरारोहा प्रवाते कदली यथा। ऊरुभ्यामुदरं छाद्य बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदती वरवर्णिनी। दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श दीनां दुःखार्तां नावं सन्नामिवार्णवे। असंवृतायामासीनां धरण्यां संशितव्रतां छिन्नां प्रपतितां भूमौ शाखामिव वनस्पतेः। मलमण्डनदिग्धाङ्गीं मण्डनार्हाममण्डनां मृणालीपङ्कदिग्धेव विभाति न विभाति च। समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः। सुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां चेष्टमानामथाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना। वृत्तशीले कुले जातामाचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले। सन्नामिव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणामाशां प्रतिहतामिव। आयतीमिव विध्वस्तामाज्ञां प्रतिहतामिव दीप्तामिव दिशं काले पूजामपहतामिव। पौर्णमासीमिव निशां तमोग्रस्तेन्दुमण्डलां पद्मिनीमिव विध्वस्तां हतशूरां चमूमिव। प्रभामिव तमोध्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव। उत्पृष्टपर्णकमलां वित्रासितविहङ्गमां हस्तिहस्तपरामृष्टामाकुलामिव पद्मिनीं। पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजया हीनां कृष्णपक्षे निशामिव। सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानामिवोष्णेन मृणालीमचिरोद्धृतां। गृहीतामालितां स्तम्भे यूथपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव। एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीलदापाये वनराज्यामहीमिव। उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनामल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम्। समीक्षमाणां रुदतीमनिन्दितां
सुपक्ष्मताम्रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीम् प्रलोभयामास वधाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 19 सर्गः। जानकीकान्तस्मरणम्। जय जय राम राम।